ॐ श्रीगुरुभ्यो नमः। हरिः ॐ गणानां त्वा गणपतिगुं हवामहे कविं कवीनामुपमश्रवस्तमम् ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पद आनश्रृण्वन्नोतभस्सीदसादनम् महागणपतये नमः। शञ्च मे मयश्च मे प्रियञ्च मे नुकामश्च मे कामश्च मे सौमनसश्च मे भद्रञ्च मे श्रेयश्च मे वस्त्यश्च मे यशश्च मे भगश्च मे द्रविणञ्च मे यन्ता च मे धर्ता च मे क्षेमश्च मे धृतिश्च मे विश्वञ्च मे महश्च मे संविच्च मे ज्ञात्रञ्च मे सूश्च मे प्रसूश्च मे सीरञ्च मे लयश्च मरुतञ्च मे मृतञ्च मे यक्ष्मञ्च मे नामयच्च मे जीवातुश्च मे दीर्घायुत्वञ्च मे नमित्तञ्च मे भयञ्च मे सुगञ्च मे शयनञ्च मे सूषा च मे सुदिनञ्च मे। ॐ शान्तिः शान्तिः शान्तिः। ॐ नमो भगवते रुद्राय। ॐ नमस्ते रुद्रमन्यवकुतोत इषवे नमः। नमस्ते अस्तु धन्वने बाहुभ्यामुत ते नमः। यात इषुः शिवतमा शिवम् बभूवते धनुः। शिवाशरुत्या यातवतया नो रुद्रमृडय। याते रुद्रशिवा तनूरघोरा पापकाशिनी। तया नस्तनुवाशन्तमया गिरिशन्ताभिजाकशीः। यामिषुम् गिरिशन्तहस्ते बिभर्षस्तवे। शिवाङ्गिरित्रताम् कुरु माहि गुंसेः पुरुषम् जगत्। शिवेन वचसा त्वा गिरिशाच्छावदामसि। यथा नः सर्वमिज्जगदयक्ष्मगुम् सुमना असत्। अध्यवोचदधिवक्ताम् कथमो दैव्योऽभिषक्। अहेगिश्च सर्वाञ्जम्भयन् सर्वाश्च यातु धान्यः। असव्यस्ताम्रो अरुणबुत बभ्रुः सुमङ्गलः। ये चेमागुम् रुद्रा अभितो दिग्जुश्रिताः सहस्रशो वैशाखुम् हेडयीमहे। असव्योपसत्पति नीलग्रीवो विलोहितः। उतैनम् गोपा अदृशन्नदृशन्नुदहार्यः। उतैनम् विश्वा भूतानि सदृष्टो मृडयातिनः। नमो अस्तु नीलग्रीवाय सहस्राक्षाय मीढुषे। अथो ये अस्य सत्त्वान्मोहन्तेभ्यो करन्नमः। प्रमुञ्च धन्वनस्त्वमुभयोरात्नियोर्ज्याम्। याश्च ते हस्त इषवः पराता भगवो वपा। अपतत्यधनुस्त्वगुम् सहस्राक्षशतेषु हे। निशीर्य शल्यानाम् मुखाशिवो नः सुमना भव। विद्यन् धनुः कपर्दिनो विशल्यो बाणवागुम् उता। अनेशन्नस्येषव आभुरस्य निषङ्गतिः। याते हेतिर्मीढुष्टमहस्ते बभूवते धनुः। तयास्मान् विश्वतस्त्वमयक्ष्मया परिभुजा। नमस्ते अस्त्वायुधायानातताय धृष्णवे। उभाभ्यामुत ते नमो बाहुभ्याम् तव धन्वने। परिते धन्वनो हेतिरस्मान् वृणक्तु विश्वतः। अथो य इषुधस्तवारे अस्मन्निधेहितम्। शम्भवे नमः। नमस्ते अस्तु भगवन् विश्वेश्वराय महादेवाय त्र्यम्बकाय त्रिपुरान्तकाय त्रिकाग्निकालाय कालाग्निरुद्राय नीलकण्ठाय मृत्युञ्जयाय सर्वेश्वराय सदाशिवाय श्रीमन्महादेवाय नमः। नमो हिरण्यवाहवे सेनान्ये दिशाम् च पतये। नमो नमो वृक्षेभ्यो हरिकेशेभ्यः पशूनाम् पतये। नमो नमः सस्पिञ्जराय कृषीमते पथीनाम् पतये। नमो नमो बभ्रुषाय विव्याधिनेन्नानान् पतये। नमो नमो हरिकेशायोपवीतिने पुष्टानाम् पतये। नमो नमो भवस्य हेत्यै जगताम्
पतये नमो नमो रुद्राय दत्ताविने क्षेत्राणाम् पतये नमो नमः सूताय हन्त्याय वनानाम् पतये नमो नमो रोहिताय स्थपतये वृक्षाणाम् पतये नमो नमो मन्त्रिणे वाणिजाय कक्षाणाम् पतये नमो नमो भुवन्तये वारिवस्कृतायूषधीनाम् पतये नमो नमः उच्चैर्घोषाय क्रन्दयते पत्नीनाम् पतये नमो नमः कृत्स्नवीताय धावते सत्त्वनाम् पतये नमः नमः सहमानाय निर्व्याधिनाव्याधिनीनाम् पतये नमो नमः ककुभाय निषङ्गिणे स्तेनानाम् पतये नमो नमो निषङ्गिण इषुधिमते